श्रीराम सहस्रनाम स्तोत्रं विनियोगः ॐ अस्य श्री राम श्रीरामसहस्रनां स्तोत्रमहामन्त्रस्य भगवन् ईश्वर ऋषिः अनुष्टुप्छन्दः श्रीरामः परमात्मा देवता श्रीमन्महाविष्णुरिति बीजम् गुणभिन्न गुणभिन्ननिर्गुणो महानीतिशक्तिः संसारतारको राम इति मन्त्रः सच्चिदानन्दविग्रह इति कीलकम् अक्षयः पुरुषः साक्षीति कवचम् अजेयः सर्वभूतानाम् इत्यस्त्रं राजीवलोचनः श्रीमन् इति ध्यानम् श्रीरामप्रीत्यर्थे दिव्यसहस्रनां जपे विनियोगः नीलाम्बुज्यामलकोमलाङ्गम् सीताशमारोपितवामभागं पाणो महासायकचारुचापम् नमामि रामं रघुवंशनाथं श्रीपरमात्मने नमः अथ स्तोत्रं राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः राम सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः परार्थेकप्रयोजनः विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः सर्वज्ञः वालिमर्दनः बालिमर्दनः ज्ञानभाव्योपरिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः हरध्वंसि प्रतापवान् द्युतिमानात्मवान् वीरो अरिमर्दनः विश्वरूपो विशालाक्षः प्रभुपरिव्रणो दृढः एषः खड्गधरः श्रीमान् कौसलेयो नसूयकः विपुलांशो महोरस्कः परमेष्टिपरायणः सत्यव्रतः सत्यसङ्गो गुरुः परमधार्मिकः लोकज्ञो लोक्यवध्यश्च लोकात्मा लोककृत्परः अनादिभगवन्सेभ्यो जितमायो रघुद्वः दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गुप्ता सर्वदेवमयो हरिः सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः सौम्यो दण्डे सर्वकोविदः कविसुग्रीववरदः सर्वपुण्याधिप्रदः भव्यो जितारिसंवर्गो महोदारो घनासनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषश्चतुर्बाहु सर्वा वासो दुराशदः स्मृतिमान वीर्यवान् प्रभुः धीरोदान्तो घनश्यामः सर्वायुद्विशारदः अध्यात्मयोगनिलयः सुमनालक्ष्मणाग्रजः सर्वतीर्थमयं सूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रमकरो वर्गी शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्गेयः पूर्णः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अविवन्द्यो महाकायो विनीतात्मा वीतरागः तपस्वीशो जनीश्वरः कल्याणप्रकृतिः कल्पः सर्वे सह सर्वकामदः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः भाजिष्णुः सा नो भोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवं विमोचनं देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःखविमोक्षकृत् विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वधृत् नित्यो नियत्कल्याणः सीता शोकविनाशकृत् काकुत्सपुण्डरीकाक्षो विश्वामित्रभयापः मारीचमथनो रामो विराघवपण्डितः दुःस्वप्ननाशनो रम्यः किरीटीतिदशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्स्वरूपी तत्त्वज्ञः तत्त्ववादिषु विक्रमः भूतात्मा भूता कालज्ञानी महापटुः अनिर्विष्णो गुणग्राहि निष्कलङ्कलङ्कः स्वभावभद्रशत्रुघ्नः केशवस्ताणुरीश्वरः भूतादीशम्भुरादित्यः इष्टविष्टः स्वास्वतो ध्रुवः कवचीकुण्डलीचक्री खड्गीभक्तजनप्रियः अमृत्युर्जन्मरहितः सर्वजित्सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिगुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विश्वक्षीनो महातपः लोकाध्यक्षो महाबाहुर्मृतो वेदवित्तमः महा। सद्गति शास्ता विश्वयोनिर्महाद्युतिः उतीन्द्र ऊर्जितः प्रांशुर् रूपेन्द्रो वामनो धनुर्वेदोऽभिधाता च ब्रह्मा विष्णुश्च शङ्करः हंसो मरीचिगोविन्दो रत्नगर्वो महामतिः व्यासो वाचस्पति सर्व दर्पिता सुरमर्दनः जानकीवल्लभः पूज्यः प्रकटः प्रीतिवर्धनः सम्भवोऽतीन्द्रियो वेद्यो निर्देशो जामवत्प्रभु मदनो मथनो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणे साधुर्जटायुर्प्रीतिवर्धनः नेकरूपो जगन्नाथ सुरकायहितं स्वयम्भुः जितक्रोधो जितारातिः प्लवगाधिपराजयत् वसुधः सुभुजोऽनेक मायोभव्यप्रमोदनः चण्डा सुसिद्धिदः कल्पः शरणागतवत्सलः अगधोरोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रीवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपदृग् वसिष्ठो ग्राह्मणि श्रीमान् अनुकूलः प्रियंवदः अतुलः सात्विको धीरः सरासन्विशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमास्ताटकान्तकः प्राणः कमठः कमलापतिः गोवर्धनधरो मत्स्य रूपः कारुण्यसागरः कुम्भकर्णप्रभेत्ता च गोपीगोपालसंवृतः मायाविश्वापनो व्यापी रेणुकेयबलापः पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोक भरितो भरताग्रजः श्रीधरः सद्गतिर्लोक नारायणो बुधः मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदुरुपतिर्भूतावास सुविक्रमः तेजोधरोधराधारश्चतुर्मूर्तिर्महानिधि चारुरमर्दनो दिव्यः शान्तो भरतवन्दितः शब्दातिगोगम्भीरात् कोमलाङ्गप्रजागरः लोकगर्भशेषयी क्षीराब्धिनिलयो मलः आत्मयोनिर्दीनात्मा सहस्राक्षः सहस्रपाद अमृतासुरमहागर्भो निवृत्या विषयस्पृह त्रिकालज्ञो मुनिः साक्षी विहाय शकति कृतिः पर्जन्यः कुमुदो भूता वासः कमललोचनः श्रीवत्सवक्षा श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोका, लोका रिमर्दनः सेवकप्रियः सनातनतमो मेघ श्यामलो राक्षसात्कृत दिव्यायुधरः श्रीमान् प्रमे योजितेन्द्रियः भूदेववन्ध्यो जनक प्रियकृत्प्रपितामह उत्तमः सात्विकः सत्य सत्यसङ्गस्त्रविक्रमः सुब्रतः सुलभा सूक्ष्म सुघोष सुखदा सुधिः दामोदरोच्युतः सारङ्गी वामनो मथुराधिपः देवकीनन्दनः सौरि सूरः कैटवमर्दनः सप्ततालप्रभेत्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणतः कविः संवत्सरः ऋतुपक्षो ह्ययनं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापि निराङ्कुलः अनादिनिधनं सर्व लोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखतिगोविद्या राशिपरमगोचरः शेषो विशेषो विगतः कलमसोरगुणायकः वर्णश्रेष्ठो वर्णवाद्यो वर्ण्यो वर्ण्यगुणाज्ज्वलो कर्मसाक्षिमरश्रेष्ठो देवदेवः सुखप्रदः देवाधिदेवो देवर्षि देवासुर्नमस्कृतः सर्वदेवमयश्चक्रे सारङ्गपाणिरनुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिपुरुषोऽव्ययः अहिल्यापावनः स्वामी पितृभक्तो वरप्रदः न्यायो न्यायी नयीन् श्रीमान् न्ययो नगधरो ध्रुवः लक्ष्मीविश्वभराभर्ता देवेन्द्रो बलिमर्दनः बाणारिमर्दनो यज्वा अनुत्तमो मुनिसेवितः शिवध्यान तत्परः परमः परः सामगानप्रियो क्रूरः पुण्यकीर्तिसुलोचनः पुण्यः पुण्याधिका पूर्वा पुण्यः पूरयिता रविः जटिलः कलमसाध्वान्त प्रभञ्जनविभावसुः अव्यक्तलक्षणो व्यक्तो दशास्य द्वीपकेसरि कलानधिकलारूपो कमलानन्दवर्धनः जयोजितारिसर्वादि समनुभवभञ्जनः अलङ्करिष्णुप्रचलो रोचिष्णुविक्रमोत्तमः अंशुशब्दपतिशब्द गोचरो रञ्जनो रघु प्रणवो मालि स्थूला सूक्ष्मो विलक्षणः आत्मयोनिर्योनिश्च सप्तजिह्वसहस्रपात् सनातनतमस्त्रग्वी पेषलोजविनां वरः शक्तिमान् शङ्कभृन्नाथ गदा पद्मरथाङ्कभृत् निरीहो निर्विकल्पश्च चिद्रूपो वित्तसाध्वसः शतानः सहस्राक्ष शतमूर्तिर्घनप्रभ हृतपुण्डरीकशयनः कठिनो द्रव एव च उग्रो गृहपते कृष्णो समर्थोऽनर्थनाशनः अधर्मशत्रुरक्षोघ्न पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुल्ललाटा सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृद्वसी नरो नारायणः श्यामः कपर्दिनीललोहितः नरो नारायणः श्यामः कपर्दिनीललोहितः रुद्रः पशुपतिस्ताणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिश्वा विरिञ्चो विष्टरस्रवा अक्षोभ्यः सर्वभूतानां चण्डः सत्यपराक्रमः वालखिल्यो महाकल्पः कल्पवृक्षः कल्प कलाधरः निदाघस्तपनो मोघः लक्ष्मणः परबलाप्रहेत् कवन्दमथनो दिव्यः कम्बुग्रीवः शिवप्रियः शङ्खो नीलः सुनिष्पन्नः सुलभशिशिरात्मकः अंशसृष्टोऽतिथिसूरः प्रमाथि पापनाशकृ वसुश्रवाकव्यवाह प्रतप्तो विश्वभोजनः रामो नीत्पलश्या रामो नीलोत्पलश्यामो ज्ञानस्कन्दो महाद्युतिः पवित्रपादपापारिर्मणिर्पूरो नभो गतिः उत्तारणो दुष्कृतिः दुर्घोषो दुःसहो भयः धर्मी धर्मकृपाकरः भर्गो विवश्वान्नादित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयः सद्मसन्मयः नक्षत्रमालिनाकेशः स्वाधिष्ठान् षडाश्रयः चतुर्वर्गफलो वर्णि शक्तित्रयफलं निधिः निधानगर्भो निर्व्याजो गिरीशो व्यालमर्दनः श्रीवल्लभशिवारम्भ शान्तिर्भद्रसमञ्जसः भूयसो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थकालज्ञानीमहाभटुः परार्थावृत्तिरचलो विविक्तः श्रुतिसागरः स्वाभावभद्रो मध्यस्थ संसारभयनासनः वेद्यो वैद्यो व्यगोप्ता सर्वा मरमुनीश्वरः सुरेन्द्रः कर्णं कर्म कर्मकृत्कर्मधोक्षजः ध्येयो धुर्योधराधीश सङ्कल्पः सर्वरीपतिः विष्णुजिष्णुविभु यज्ञो यज्ञेशो यज्ञपालकः प्रवविष्णुक्लसद्विष्णु लोकात्मा लोकभावनः केशवकेशिहाकाव्यः कविकारणकारणं कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विश्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान्पुरुषोत्तमः वैकुण्ठपुण्डरीकाक्ष कृष्णासूर्यसुरार्चिता नारसिंहो महाभीमो वक्रद्रष्टो नखायुदा आदिदेवो जगत्कर्ता योगीसुगरुड्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषिकेशो धाता दामोदरप्रभो त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशप्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियच्युतः सत्यसत्यकीर्तिर्धुतिस्मृतिः कारुण्यकरुणो व्यासः पापः शान्तिवर्धनः संन्यासी शस्त्रतत्त्वज्ञो मन्दराद्रिनिकेतनः बदरीनिलयः सान्तस्तपस्वी वैद्युतः प्रभः भूतावासो गुहावासः श्रीनिवासश्रियः पतिः तपोवासो मुदावास सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्ति पुराणज्ञः पुण्यदा पुण्यवर्धनः शङ्खे चक्रे गदा सारङ्गे लाङ्गले मुसलिहले किरीटे कुण्डलीहारे मेखले कवचे ध्वजे महावीर्यः शत्रुजिच्छत्रुतापनः शास्ताशास्त्रकरशास्त्रं शङ्करं शङ्करस्तुतः सारथी सात्विकः स्वामी सामवेदप्रियसमः पवनः साहसः शक्तिः सम्पूर्णाङ्गसुमृद्धिमान् स्वर्गदा कामदः श्रीदा कीर्तितो कीर्तिनासनः मोक्षदा पुण्डरीकाक्षा क्षीराब्धिकृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनासनः सर्वदेवो जगन्नाथ सर्वलोकमहेश्वर सर्गस्त्यन्तकृद्देव सर्वलोकसुखावः अक्षयः शाश्वतोऽनन्तो क्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्म निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभूनित्य परमात्मा सनातनः अचलो निर्मलो व्यापि नित्या तृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्योमृतभाषणः आजानुबाहुसुमुखः सिंहस्कन्दो महाभुजा सत्यवान्गुणसम्पन्ना स्वयं तेजासुदीप्तिमान् कालात्मा भगवन् कालः कालचक्रप्रवर्तकः का। नारायणः परं ज्योतिः परमात्मा सनातनः विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूसुहृच्छातः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वः श्रीमानाश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः छेता नारायणं परः अनादिनिदनस्त्रष्टा प्रजापतिर्पतिर्हरि नारसिंहो हृषिकेश सर्वात्मा सर्वदृग्वसे जगस्तस्थुश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्धा विश्वात्मा विष्णुविश्वदृग्गव्ययः पुराणपुरुषस्तृष्टा सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धामः पराकाशः परात्परः अच्युता पुरुषकृष्णः शाश्वतः शिव ईश्वरः नित्य सर्वगतस्ताणुर् उग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृलोकभृद्विभुः रामा श्रीमान् महाविष्णुर्जिष्णुदेवहिताभः तत्त्वात्मा तारकं ब्रह्मान् शाश्वतः सर्वसिद्धिदः आकारवाच्यो भगवन् श्रीभुर्नीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यासम्पूर्णकामश्च नैसर्गिकसुहृत्सुखि जलधि शरण्य सर्वदेहिनां श्रीमन्नारायणस्वामी पतिरीश्वरः श्रीसा शरण्यो भूतानां संसृताभीष्टदायकः अनन्त श्रीपतिर्रामो गुणभिन्नुर्गुणो महान् इति आनन्दरामायणे वाल्मीकये श्रीरामसहस्रनामस्तोत्रं सम्पूर्णम्